सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। अथ पञ्चमोऽध्यायः। ऋषय ऊचुः सुदसुदमहाभाग श्रुतं माहात्म्यमुत्तमम् अधुना श्रोतुमिच्छामः पुराणश्रवणे विधिं। सूत उवाच श्रूयतां मुनयः सर्वे पुराणश्रवणे विधिं नराणां शृण्वतां येन सिद्धिः स्यात् सर्वकामिकी। आदौ दैवज्ञमाहुः मुहूर्तं कल्पयेत् सुधीः आरभ्य शुचिमासं तु मासषट्कं शुभावहम् हस्ताश्विमूलपुष्यर्षे ब्रह्ममैत्रेन्द्रवैष्णवे सदितौ शुभवारे च पुराणश्रवणं शुभं गुरुभाद्वेदवेदाब्ज शराङ्गाब्दिशुनैक्रमात् धर्मातिरिन्दिरा प्राप्तिः कार्यसिद्धिः परं सुखं पीडादभूपदि भयं ज्ञानप्राप्तिक्रमात् फलं पुराणश्रवणे चक्रं शोधये शिवभाषितम् अथवा प्रीतये देव्या नवरात्रचतुष्टये शृणुयादन्यमासेऽपि तिथिवारक्षदोदिते संभारं तादृशं कार्यं विवाहादौ च यादृशं नवाहयज्ञे चाप्यस्मिन् विधेयं यत्नदो बुधैः सखाया बहवः कार्या दम्भलोभविवर्जिताः चतुराश्च वदन्यश्च देवी भक्तिपराहराः प्रेष्या यत्नेन वार्तेयं देशे देशे जने जने आगन्तव्यमिहावश्यं कदा देव्या भविष्यति सौराश्च गणपत्याश्च शैवा शाक्ताश्च वैष्णवाः सर्वेषामपि सेव्येयं यदो देवा सशक्तयः श्रीमद्देवी भागवत पीयूषरसलोलुपैः आगन्तव्यं विशेषेण कदार्थं प्रेम तत्परैः ब्राह्मणाद्याश्च ये वर्णाः स्त्रियश्च श्रमिणस्तदा सकामाश्चाभिनिष्कामा पातव्यं तैक्रधामृतं नावकाशः कदाचित् स्यान् नवाहस्रवेण पितैः आगन्तव्यं यथा कालं यज्ञे पुण्याक्षणस्थितिः विनयेनैव कर्तव्यम् एवमाकारणं नृणाम् आगतानां च कर्तव्यं वासस्थानं यथोचितं कदा स्थानं प्रकर्तव्यं भूमौ मार्जनपूर्वकं लेपनं गोमयेनाथ विशालायां मनोरमं कार्यस्तु मण्डपो रम्यो रम्भास्तम्भोपशोभितः विधानम् अपुरिष्टातु पदाकाध्वजराजितः वक्तुश्चैवासनं दिव्यं सुखास्तरणसंयुतं रचितव्यं प्रयत्नेन प्राङ्मुखं वाचुरङ्मुखं यदोचितानि कुर्विद शृणुतामाससानि च नृणां चैवादनारीणां कदा श्रवणहेतवे वाग्मीदादश्च शास्त्रज्ञो देव्याराधन तत्परः दयालुर्निस्पृहो दक्षो धीरो वक्तोत्तमो मदः ब्रह्मण्यो देवता भक्तः कदा रसपरायणः उदारो लोलुपो नम्रः श्रोता हिंसादिवर्जितः पाखण्डनिरतो लुब्धः श्रैणो धर्मध्वजस्तदा निष्ठुरक्रोधनो वक्ता देवी यज्ञेन शस्यते संशयेच्छेदनायैकः पण्डितश्च तदा गुणः श्रोतृबोधकृतव्यग्रः कार्यो वक्तु सहायकृत् मुहूर्तद्दिवसादर्वाग् वक्तृश्रोतादिर्जनैः कर्तव्यं क्षौरकर्मादि ततो नियमकल्पनम् अरुणोदयवेलायां स्नायाचौचं विधाय च सन्ध्यां तर्पणकार्यं च नित्यं संक्षेपतश्चरेत् कदा श्रवणयोग्यत्यौ सिद्धये गाश्च पदापयेत् समस्तविघ्नहर्तारम् आदौ गणपतिं यजेत् कलशं चापि संस्थाप्य पूजये तत्र दिग्भवान् वडुकं क्षेत्रपालं च योगी निर्मातृकास्तदा तुलसीं चाभिसम्पूज्य ग्रहान् विष्णुं च शङ्करं नवाक्षरेण मनुना पूजये जगदम्बिकां
सर्वोपचारै सम्पूज्य श्रीभागवतपुस्तकं श्रीदेव्यां वाङ्मयीं मूर्तिं यदा वच्छोभनाक्षरं कदा विघ्नोपशान्त्यर्थं वृणुयात् पञ्चबाणवान् जाप्यो नवार्णमन्त्रस्तैः पाड्यः सप्तशतीस्तवः प्रदक्षिणनमस्कारान् कृत्वान्ते स्तुतिमाचरेत् कात्यायनि महामाये भवानी भुवनेश्वरी संसारसागरे मग्नं मामुद्धर कृपामये ब्रह्मविष्णुशिवाराध्ये प्रसीद जगदम्बिके मनोभिलक्षितं देवी वरं देहि नमोऽस्तुते इति सम्प्रार्थ्य शृणुयात् कदा नियतमानसः वक्तारं चाभिसम्पूज्य व्यासबुद्ध्या तदात्मवान् माल्यालङ्कारवास्त्रैद्यैः सम्भूष्य प्रार्थये च तं सर्वशास्त्रेऽधिहासज्ञ व्यासरूप नमोऽस्तुते कदा चन्द्रोदयेनान्द तमः संस्तोमं निराकुरु तदग्रे तु नवाहान्दं कर्तव्या नियमा सदा विप्रादीनुपदेशाद्यौ सम्भूज्योपविशेत् स्वयं श्रोतव्यं सावधानेन चतुर्वर्गफलाप्तये गृहपुत्रकळत्राब्ध धनच्छिन्तामपास्य च सूर्योदयं समारभ्य किञ्चित् सूर्येऽवशेषिते मुहूर्तमात्रं विश्रम्य मध्याह्ने वाचयेत् सुधीः मलमूत्रजया लैषां लघुभोजनमिष्यते हविष्यानं वरं भोज्यं सकृदेव कदार्थिना अथवा स्यात् फलाहारी पयो भुग्वा कृदाशनक यदान्यास कदा विघ्न तदा कार्यं विचक्षणैः कदा श्रवणनिष्ठानां वक्ष्यामि नियमं द्विजाः ब्रह्मविष्णुमहेशानां मध्ये ये भेददर्शिनः देवी भक्तिविहीनाये पाखण्डा हिंसगा खलाः विप्रद्रुहो नास्तिगाये न ते योग्या कदा श्रवे ब्रह्मस्वहरणे लुब्धाः परदारदनेषु च देवस्वहरणे तेषां नाधिधारत् सदाश्रवे ब्रह्मचारी तु भूयाशी सत्यभक्ता जितेन्द्रियः कदा समाप्तौ भुञ्जित पुत्पुत्रावल्यां यत्रात्मवान् वृन्दागं च कलिन्दं च तैलं च द्विदलं मधु दग्धं मन्यं पर्युषितं भावदुष्टं त्यजेद्व्रती आमिषं च मसूरानम् उदगाख्यो दृष्टमेव च रसोनं मूलगं हिंगुं पलाकृतं गुञ्जनं तदा कृष्णामण्डनलिकाशागं न भोजित कदा व्रती कामं क्रोधं मदं लोभं दम्भं मानं च वर्जयेत् विप्रो दृक्पतितव्रात्या अश्वपाकयवान्यन्दैः उदक्यया वेदबाह्यैर्न वद्येद्य कदा व्रती वेदगो गुरुविप्राणां स्त्रीराज्ञा महदां तदा देवानां देवभक्तानां न निन्दां शृणुयादपि विनयं चार्जवं शौचं दया च मिदभाषणम् उदारं मानसं चैव कुर्याद्यस्तु कदा व्रती श्वत्री कुष्ठी क्षयी रुक्मो भाग्यहीनश्च पापकृत् दरिद्रश्चानपत्यश्च भक्त्ये मां शृणुयात् कथां वन्द्या वा काकवन्द्या वा दुर्भगा वा मृदार्भगा पदगर्भगनाया च ता विश्राव्य तदा कदा धर्मार्थकाममोक्षांश्च यो वाञ्छति विनाश्रमं भगवत्या भागवतं श्रोतव्यं तेन यत्नदः कदा दिनानि चैतानि नवयज्ञै समानिः तेषु दत्तं हुदं जप्तम् अनन्तफलं भवेत् एवं व्रतं नवाहं तु कृद्वोद्वापनमाचरेत् महाष्टं ईवृतं दद्वा तदा कार्यं फलेप्सुभिः निष्कामा श्रवणेनैव पूता मुक्तिं व्रजन्ति भोगमोक्षप्रदा नृणां यदो भगवती परा पुस्तकस्य च वक्तुश्च पूजा कार्या तु नित्यशः वक्त्रा दत्तं प्रसादं तु गृह्णीयात् भक्तिपूर्वकं कुमारी पूजये नित्यं भोजयेत् प्रार्थयेत् च यः सुवासिनी च विप्रांश्च तस्य सिद्धिर्न संशयः गायत्र्या नाम साहस्रं
समातावददा पठेत् विष्णोर्नाम सहस्रं च सर्वदोषोपशान्तये यस्य स्मृत्या च नामोक्त्या तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति तस्माद् विष्णुं च कीर्तयेत् देव्या सप्तशती मन्त्रैः समाप्तौ होममाचरेत् देवी माहात्म्यमूलेन नवार्णमनुनाथवा गायत्र्या तदवा होमः पायसेन ससर्पिषा यदो भागवतं त्वेतद् गायत्रीमयम् ईरितं प्रवाचकं तोषयेत् सम्यक् वस्त्रभूषादनादिभिः प्रसन्ने वाचके सर्वाः प्रसन्ना तस्य देवता ब्राह्मणन् भोजयेत् भक्त्या दक्षिणाभिश्च तोषयेत् पृथिव्यां देवरूपास्ते तुष्टेष्वेष्टिस्थितं फलं सुवासिनी कुमारीश्च देवी भक्त्या च भोजयेत् ताभ्योऽपि दक्षिणां दत्त्वा प्रार्थयेत् सिद्धिमात्मनः दद्यादानानि चान्यानि सुवर्णं गापयस्विनीः हयानि भान्मोदिनीं मेदिनीं च तस्य स्यादक्षयं फलं देवी भागवतं चैच लिखितं शोभनाक्षरं हेमसिंहासने स्थाप्यं पट्टवस्त्रेण वेष्टितम् अष्टम्यां वा नवम्यां च वाजगायार्चिताय च दद्यात् च भोगान् भुक्तेव दुर्लभं मोक्षमाप्नुयात् दरिद्रो दुर्बलो बालस्तरुणो जरडोऽपि वा पुराणवेता वन्द्यः स्यात् पूज्यो मान्यश्च सर्वदा सन्ति लोकस्य बहवो गुरवो गुणजन्मदः सर्वेषामपि तेषां च पुराणज्ञः परो गुरुः पौराणिको ब्रह्मणस्तु व्यासासनमश्रितः अस्मात् ते प्रसङ्गे तु नमस्कुर्यान्न कस्यचित् पौराणकीं कथां दिव्यां येऽपि शृण्वन्त्य भक्तितः तेषां पुण्यफलं नास्ति दुःखदारिद्र्यभागिनाम् असम्पूज्य पुराणं तु ताम्बूलकुसुमादिभिः ये शृण्वन्ति कथां देव्यास्ते दरिद्रा भवदिः कीर्त्यमानां कथां त्यक्त्वा ये व्रजन्त्यन्यतो नराः भोगान्तरे प्रणश्यन्ति तेषां दाराश्च सम्पदः ये च तुङ्गासनारूढाः कथां शृण्वन्ति दाम्भिकाः ते वायसा भवन्त्यत्र भुक्त्वा निरयदातनम् ये चाड्यासनः संस्थाश्च ये वीरासनसंस्थिताः शृण्वन्ति च कथां दिव्यां ते सूर्यर्जुनशाखिनः कथायां कीर्त्यमानायां ये वदन्ति दुरुतरं रासभास्ते भवन्तीह कृकलासास्ततपरं निन्दति ये पुराणज्ञान् कथां वा पापहारिणीं ते तु जन्मशतं दुष्टाः शुनकान्यूनः संशयः ये शृण्वन्ति कथां वक्तुः समानासनसंस्थिताः गुरुतल्पसमं पापं लभन्ते नरकालयाः ये चाप्रणम्य शृण्वन्ति ते भक्तिविशद्रुमाः शयाना येऽपि शृण्वन्ति भवत्यज्जगराहयः ये कदाचन पौराणीं न शृण्वन्ति कथां नराः ते घोरं नरकं भुक्त्वा भवन्ति वनसूकराः ये कथां नानुमोदन्ते विघ्नं कुर्वन्ति ये षडाः कोट्यब्दं निरयं भुक्त्वा भवन्ति ग्रामसूकराः आसनं भोजनं द्रव्यं फलं वस्त्राणि कम्बलं पुराणज्ञाय यज्जन्ति ते व्रजन्ति हरे पदं पुराणपुस्तकस्यापि सेट्पट्टवसनं नवं प्रयच्छन्ति शुभं सूत्रं ते नरासुखभागिनः पुराणानां तु सर्वेषां श्रवणाद्यत्फलं लभेत् तस्माच्च गुणं पुण्यं देवी भागवता लभेत् यदा सरित्सु प्रवरा गङ्गादेवेषु शङ्करः काव्ये रामायणं यद्वा ज्योतिष्मत्सु यथा रविः आह्लादकानां चन्द्रश्च धनानां च यदा यशः क्षमावतां यथा भूमिर् गाम्भीर्ये सागरो यथा मन्त्राणां चैव सावित्री पावनाशे हरिस्मृतिः अष्टादश पुराणानां
देवी भागवतं तदा येन केन्याप्युपायेन नवकृत्वा शृणोति चेत् न शक्यं तत्फलं वक्तुं जीवमुक्तः स एव राजशत्रुभये प्राप्ते महामारीभये तदा दुर्भिक्षे राष्ट्रभङ्गे च तच्छान्त्यै शृणुयादिदम् भूतप्रेतविनाशाय राज्यलाभाय शत्रुतः पुत्रलाभाय शृणुया देवी भागवतं द्विजाः श्रीमद्भागवतं यस्तु पठेद्वा शृणुयादपि श्लोकार्धं श्लोकपादं वा स यादि परमाङ्गतिं भगवत्या स्वयं देव्या श्लोकार्धेन प्रकाशितं शिष्यप्रशिष्यद्वारेण तदेव विपुलीकृतं न गायत्र्या परो धर्मो न गायत्रा परं तपः न गायत्रा समो देवो न गायत्रा परो मनुः गातारं त्रायते यस्मात् गायत्री तेन शोच्यते सात्र भागवते देवी सहस्रस्य प्रतिष्ठिताम् अधो भागवतस्यास्य देव्या प्रतिकरस्य च महान्त्यपि पुराणानि कलानार्हति षोडशीं श्रीमद्भागवतं पुराणमलं यद्ब्राह्मणां धनं धर्मो धर्मसूतेन यत्र गदितो नारायणेनामलः गायत्रा च रहस्यमत्र च मणिद्वीपश्च संवर्णितः श्रीदेव्या हिमभृद्भृदे भगवती गीता च गीता स्वयं तस्मान्नास्य पुराणस्य लोकेऽन्यत्सदृशं परम् अध सदैव संसेव्यां देवी भागवतं द्विजाः यस्या प्रभावमखिलं न हि वेददादा नो वा हरिर्न गिरिशो न हि चाप्यनन्दः अंशाशका अपि च ते कृमुतात्यदेव तस्यै नमोऽस्तु सततं जगदम्बिकाया यत्पादपङ्कजरजः समवाप्य विश्वं ब्रह्मा सृजित्यनुदिनं च बिभर्ति विष्णुः रुद्रश्च संहरति नेतर समार्था तस्यै नमोऽस्तु सततं जगदम्बिकायै सुधाकूपानन्दस्त्रिदश तरुवाडी विलसति मणिद्वीपे चिन्तामणिमयगृहे चित्ररुचिते विराजन्ति माभां परवशिहृदि स्मरविन्दा नरो धृत्तो भोगं भजति खलु मोक्षं च लभते ब्रह्मेशाच्युतशक्रादेर्महर्षिर्भिरुपासिता जगदश्रेयसे साधु मणिद्वीपादिदेवता इति श्रीस्कन्दपुराणे मानसखण्डे देवी भागवतमाहात्म्ये पञ्चमोऽध्यायः समाप्तिदं स्कान्दीयं श्रीमद्देवी भागवतमाहात्म्यं सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते।